सप्तमोऽध्यायः। हरिः ॐ। उग्रश्च भीमश्च द्वान्तश्च धूनिश्च सा संहां चाभियुगवाच विक्षिपः स्वाहा। अग्निगोहृदयेनाशनिगोहृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं जज्ञा। शर्वं मतस्ताभ्यामीशानं मन्युना महादेवमन्तः परशव्येनोग्रं देवं वरिष्ठो नावशिष्टानो शृङ्गीरिकोशाभ्याम्। उग्रं लोहितेन मित्रग्रुं सौव्रत्येन रुद्रं दौर्व्रत्येनेन्द्रं प्रक्रीणेन मरुतो बलेन साध्यान् प्रमुदा। भवस्य कण्ठ्यगो रुद्रस्यान्तः पार्श्व्यां महादेवस्य चक्रच्छर्वस्य वरिष्ठो पशुपतेः पुरीतत। लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुसेभ्यः स्वाहा मागुसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा सञ्जासाय स्वाहा व्यासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यागुस्वाहा। ॐ तत्सत्।